नमो आंजनेयं नमो दिव्यकायं नमो वायुपुत्रं नमो सूर्यमित्रं नमो निखिलरक्षाकरं रुद्ररूपं नमो मारुतिं कामदूतं नमामि नमो वानरेशं नमो दिव्यभासं नमो वज्रदेहं नमो ब्रह्मतेजम् गुरुर्ब्रह्मा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्विष्णुः गुरुर्देवो गुरुर्देवो महेश्वरः महेश्वरः गुरुस्साक्षात् गुरुस्साक्षात् परंब्रह्मा परंब्रह्मा तस्मै तस्मै श्रीगुरवे नमः श्रीगुरवे नमः श्रीवेङ्कटाचलाधीशम् श्रीवेङ्कटाचलाधीशम् श्रियाध्यासितवक्षसम् श्रितचेतनमन्दारम् श्रितचेतनमन्दारम् श्रीनिवासमहं भजे श्रीनिवासमहं भजे अथ संकल्पः अथ संकल्पः श्रीमतो श्रीमते आदिवराहक्षेत्रे आदिवराहक्षेत्रे विराजमानस्य विराजमानस्य अखिलाण्डकोटि अखिलाण्डकोटि ब्रह्माण्डनायकस्य ब्रह्माण्डनायकस्य पद्मावती जाने श्री पद्मावती जाने भगवतः भगवतः वेंकटेश्वर स्वामिनः श्री वेंकटेश्वर स्वामिनः सन्निधौ सन्निधौ धर्म विग्रहस्य धर्म विग्रहस्य श्री रामचंद्र प्रभो श्री रामचंद्र प्रभो पाद सेवकस्य पाद सेवकस्य हनुमतः हनुमतः प्रसादेन प्रसादेन अस्मिन् अस्मिन् भुवने भुवने विशूचिका विशूचिका कृमिजनिता कृमिजनिता समस्त समस्त दुष्प्रभाव दुष्प्रभाव निर्मूलन निर्मूलन द्वारा द्वारा सर्वेषां सर्वेषां आस्तिक महाजनानां आस्तिक महाजनानां सर्वविधा सर्वविधा स्थिरता सुस्थिरता सिद्ध्यर्थं सिद्ध्यर्थं विद्या विद्या वित्त वित्त व्यापार व्यापार देश देश रक्षणादि रक्षणादि रंगेषु रंगेषु सर्वतोमुख सर्वतोमुख अभिवृद्धि अभिवृद्धि द्वारा द्वारा श्रीरामराज्यस्य श्रीरामराज्यस्य पुनः पुनः स्थापनार्थं व्यवस्थापनार्थं सद्भावानां सद्भावानां संकल्पानां सत्संकल्पानां कार्याणां च सत्कार्याणां च सर्वतोमुख सर्वतोमुख विजय विजय सिद्ध्यर्थं सिद्ध्यर्थं भारतवर्षस्य भारतवर्षस्य अभिवृद्धौ अभिवृद्धौ निमग्नानां निमग्नानां अधिकारिणां अधिकारिणां सैनिकानां सैनिकानां कर्षकवणिगादीनां कर्षकवणिगादीनां उपाध्याय उपाध्याय वैज्ञानिक वैज्ञानिक वैद्यादीनां च वैद्यादीनां च सर्वेषां सर्वेषां कुटुम्बानां सकुटुम्बानां आयुरारोग्य आयुरारोग्य ऐश्वर्य ऐश्वर्य सद्बुद्धि इत्यादि सद्बुद्धि इत्यादि सर्वशुभफल सर्वशुभफल प्राप्त्यर्थं प्राप्त्यर्थं श्रीरामचन्द्र श्रीरामचन्द्र रूपान्तरस्य रूपान्तरस्य श्रीमतो श्रीमते वेङ्कटेश्वर वेङ्कटेश्वर परब्रह्मणः परब्रह्मणः श्रीमतो श्रीमते आञ्जनेयस्य च आञ्जनेयस्य च परिपूर्ण परिपूर्ण अनुग्रह अनुग्रह सिद्ध्यर्थं सिद्ध्यर्थं श्रीमतो श्रीमते वाल्मीकि वाल्मीकि रामायण रामायण अन्तर्गते अन्तर्गते सुन्दरकाण्डे सुन्दरकाण्डे यथाशक्ति यथाशक्ति सप्तदश सर्ग सप्तदश सर्ग श्लोकपारायणं श्लोकपारायणं श्री
శ్రీ హనుమంతరి హనుమంతరి మంత్రపారాయణం మంత్రపారాయణం తథా తథా దయాశతక దయాశతక లోకపారాయణం చ లోకపారాయణం చ అన్యోన్య అన్యోన్య సహాయ్యేన సహాయ్యేన ఆచార్యముఖేన ఆచార్యముఖేన కరిష్యామహే కరిష్యామహే శ్రీరామ ప్రార్థనా శ్రీరామ ప్రార్థనా రామాయ రామాయ రామభద్రాయ రామభద్రాయ రామచంద్రాయ రామచంద్రాయ మేధసే రఘునాథాయ రఘునాథాయ నాథాయ నాథాయ సీతాయ సీతాయ హరయే నమః హరయే నమః ఆంజనేయ ప్రార్థనా ఆంజనేయ ప్రార్థనా ఓష్పదీకృత ఓష్పదీకృత వారాసిం వారాసిం మశకీకృత మశకీకృత రాక్షసం రాక్షసం రామాయణ రామాయణ మహామాలా మహామాలా రత్నం వందే రత్నం వందే అనిలాత్మజం అనిలాత్మజం శ్రీ వాల్మీకి ప్రార్థనా శ్రీ వాల్మీకి ప్రార్థనా పూజంతం పూజంతం రామ రామేతి రామ రామేతి మధురం మధురం మధురాక్షరం మధురాక్షరం ఆరుహ్య ఆరుహ్య కవితా శాఖ కవితా శాఖ వందే వందే వాల్మీకి కోకిలం వాల్మీకి కోకిలం శ్రీ హనుమతే నమః శ్రీ హనుమతే నమః అథా అథా సుందరకాండే సుందరకాండే సప్తదశ సర్గః సప్తదశ సర్గః తాం దృష్ట్వా తాం దృష్ట్వా హనుమాన్ సీతా హనుమాన్ సీతా మృగశాప మృగశాప నిభేక్షణ నిభేక్షణ మృగకన్యామివ మృగకన్యామివ త్రస్తాం త్రస్తాం వీక్షమాణాం వీక్షమాణాం సమంతతః సమంతతః తాం దృష్ట్వా తాం దృష్ట్వా హనుమాన్ సీతా హనుమాన్ సీతా మృగశాప మృగశాప నిభేక్షణ నిభేక్షణ మృగకన్యామివ మృగకన్యామివ త్రస్తాం త్రస్తాం వీక్షమాణాం వీక్షమాణాం సమంతతః సమంతతః దహంతీమివ దహంతీమివ నిశ్వాసైః నిశ్వాసైః వృక్షాను వృక్షాన్ పల్లవధారిణః పల్లవధారిణః సంఘాతమివ సంఘాతమివ శోకానాం శోకానాం దుఃఖస్యోర్మిం దుఃఖస్యోర్మిం ఇవోత్థితాం ఇవోత్థితాం దహంతీమివ దహంతీమివ నిశ్వాసైః నిశ్వాసైః వృక్షాన్ పల్లవధారిణః పల్లవధారిణః సంఘాతమివ సంఘాతమివ శోకానాం శోకానాం దుఃఖస్యోర్మిం దుఃఖస్యోర్మిం ఇవోత్థితాం ఇవోత్థితాం తాం క్షమాం తాం క్షమాం సువిభక్తాంగీం సువిభక్తాంగీం వినాభరణ వినాభరణ శోభినీం శోభినీం ప్రహర్షం అతులం లేభే అతులం లేభే మారుతిః మారుతిః ప్రేక్ష్య మైథిలీం ప్రేక్ష్య మైథిలీం తాం క్షమాం తాం క్షమాం సువిభక్తాంగీం సువిభక్తాంగీం వినాభరణ వినాభరణ శోభినీ శోభినీ ప్రహర్షం ప్రహర్షం అతులం లేభే అతులం లేభే మారుతిః మారుతిః ప్రేక్ష్య మైథిలీం ప్రేక్ష్య మైథిలీం హర్షజాని చ హర్షజాని చ శోశ్రూణి శోశ్రూణి తాం దృష్ట్వా తాం దృష్ట్వా నిరేక్షణాం నిరేక్షణాం ముమోచ ముమోచ హనుమాంస్తత్ర హనుమాంస్తత్ర నమశ్చక్రే చ నమశ్చక్రే చ రాఘవం రాఘవం హర్షజాని చ హర్షజాని చ శోశ్రూణి శోశ్రూణి తాం దృష్ట్వా దృష్ట్వా అధిరేక్షణాం అధిరేక్షణాం ముమోచ ముమోచ హనుమాంస్తత్ర హనుమాంస్తత్ర నమశ్చక్రే చ నమశ్చక్రే చ రాఘవం రాఘవం
नमस्कृत्वा नमस्कृत्वा रामाय सरामाय लक्ष्मणाय च लक्ष्मणाय च वीर्यवान वीर्यवान सीता दर्शन सीता दर्शन संहृष्टः संहृष्टः हनुमान हनुमान संवृतो भवतु संवृतो भवतु नमस्कृत्वा नमस्कृत्वा सरामाय सरामाय लक्ष्मण लक्ष्मणाय च वीर्यवान वीर्यवान सीता दर्शन सीता दर्शन संहृष्टः संहृष्टः हनुमान हनुमान संवृतो भवतु संवृतो भवतु तान् दृष्ट्वा तान् दृष्ट्वा हनुमान् सीतां हनुमान् सीतां मृगशाप मृगशाप निभेक्षणं निभेक्षणं मृगकन्यामिव मृगकन्यामिव त्रस्तां त्रस्तां वीक्षमाणां वीक्षमाणां समन्ततः समन्ततः दहन्तीमिव दहन्तीमिव विश्वासैः विश्वासैः वृक्षान् वृक्षान् पल्लवधारिणः पल्लवधारिणः संघातमिव संघातमिव शोकानां शोकानां दुःखस्योर्मिं दुःखस्योर्मिं इवोत्थितां इवोत्थितां क्षमां क्षमां सुविभक्ताङ्गीं सुविभक्ताङ्गीं विनाभरण विनाभरण शोभिनी शोभिनी प्रहर्षं प्रहर्षं अतुलं लेभे अतुलं लेभे मारुतिः मारुतिः मैथिलीं मैथिलीं हर्षजानि च हर्षजानि च शोश्रूणी शोश्रूणी तान् दृष्ट्वा तान् दृष्ट्वा मदिरेक्षणं मदिरेक्षणं मुमोच मुमोच हनुमांस्तत्र हनुमांस्तत्र नमश्चक्रे च नमश्चक्रे च राघवं राघवं नमस्कृत्वा नमस्कृत्वा रामाय सरामाय लक्ष्मणाय च लक्ष्मणाय च वीर्यवान् वीर्यवान् सीता दर्शन सीता दर्शन संहृष्टः संहृष्टः हनुमान् हनुमान् संवृतो भवतु संवृतो भवतु इति सुन्दरकाण्डे सुन्दरकाण्डे सप्तदश सर्गः सप्तदश सर्गः श्रीरामस्तुतिः श्रीरामस्तुतिः आपदामपहर्तारम् आपदामपहर्तारम् दातारं सर्वसम्पदाम् दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामं लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भूयो भूयो नमाम्यहम् फलश्रुतिः फलश्रुतिः बुद्धिर्बलञ्यशोधैर्यम् बुद्धिर्बलञ्यशोधैर्यम् निर्भयत्वमरोगिता निर्भयत्वमरोगिता अजाड्यं वाक्पटुत्वं च अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत् हनुमत्स्मरणात् भवेत् हनुमते नमः श्रीहनुमते नमः अथ धन्वन्तरि ध्यानम् अथ धन्वन्तरि ध्यानम् अच्युतानन्त गोविन्द अच्युतानन्द गोविन्द विष्णो नारायणामृत विष्णो नारायणामृत रोगान्मे नाशयाशेषान् रोगान्मे नाशयाशेषान् आशु धन्वन्तरे हरे आशु धन्वन्तरे हरे आरोग्यं दीर्घमायुष्यम् आरोग्यं दीर्घमायुष्यम् बलं तेजोधियं श्रियं बलं तेजोधियं श्रियं स्वभक्तेभ्यः अनुगृह्णन्तम् स्वभक्तेभ्यः अनुगृह्णन्तम् वन्दे धन्वन्तरिं हरिं वन्दे धन्वन्तरिं हरिं धन्वन्तरेरिमं श्लोकम् धन्वन्तरेरिमं श्लोकम् भक्त्या नित्यं पठन्ति ये भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरं सुखं जीवन्ति ते चिरं ॐ
नमो भगवते वासुदेवाय नमो भगवते वासुदेवाय धन्वंतरये धन्वंतरये अमृतकलशहस्ताय अमृतकलशहस्ताय वज्रजलौकहस्ताय वज्रजलौकहस्ताय सर्वामय विनाशनाय सर्वामय विनाशनाय त्रैलोक्यनाथाय त्रैलोक्यनाथाय महाविष्णवे स्वाहा महाविष्णवे स्वाहा वासुदेवाय विद्महे वासुदेवाय विद्महे सुधाहस्ताय धीमहि सुधाहस्ताय धीमहि तन्नो धन्वंतरिहि तन्नो धन्वंतरिहि प्रचोदयातु प्रचोदयाते वृषगिरिसविधेषु वृषगिरिसविधेषु याजतो वासभाजां याजतो वासभाजां दुरितकलुषितानां दुरितकलुषितानां दूयमानादये त्वं दूयमानादये त्वं हरणविलयकाले हरणविलयकाले कान्दिसीकस्मृतीनां कान्दिसीकस्मृतीनां नरयसि बहुलीलं नरयसि बहुलीलं माधवं सावधानम् दिशि दिशि गतिविद्भिः दिशि दिशि गतिविद्भिः देशिकैर्नीयमाना देशिकैर्नीयमाना निरतरमनुकम्पे निरतरमनुकम्पे ज्ञानलग्नागुणैस्त्वम् ज्ञानलग्नागुणैस्त्वम् परिगतवृषशैलम् परिगतवृषशैलम् पारमारोपयन्ति पारमारोपयन्ति भवजलधिगतानां भवजलधिगतानां पोतपात्री भवित्री पोतपात्री भवित्री परिमितफलसङ्गात् परिमितफलसङ्गात् प्राणिनः किं पचानाः प्राणिनः किं पचानाः निगमविपणिमध्ये निगमविपणिमध्ये नित्यमुक्तानुशक्तम् नित्यमुक्तानुशक्तम् प्रसदनमनुकम्पे प्रसदनमनुकम्पे प्राप्तवत्या भवत्या प्राप्तवत्या भवत्या वृषगिरिहरिनीलम् वृषगिरिहरिनीलम् व्यञ्जितं निर्विशन्ति व्यञ्जितं निर्विशन्ति त्वयि बहुमतिहीनः त्वयि बहुमतिहीनः श्रीनिवासानुकम्पे श्रीनिवासानुकम्पे जगति गतिमिहान्यां जगति गतिमिहान्यां देवि सम्मन्यते यः देवि सम्मन्यते यः सखलु विबुधसिन्धौ सखलु विबुधसिन्धौ सन्निकर्षे वहन्त्यां सन्निकर्षे वहन्त्यां शमयति मृगतृष्णा शमयति मृगतृष्णा वीचिकाभिः पिपासाम् वीचिकाभिः पिपासाम् आज्ञां ख्यातिम् आज्ञां ख्यातिम् धनमनुचरान् धनमनुचरान् आधिराज्यादिकं वा आधिराज्यादिकं वा काले दृष्ट्वा काले दृष्ट्वा कमलवसतेः कमलवसतेः अप्यकिञ्चित् कराणि अप्यकिञ्चित् कराणि पद्माकान्तम् पद्माकान्तम् प्रणिहितवतीं प्रणिहितवतीं पालनेनन्यसाध्ये पालनेनन्यसाध्ये साराभिज्ञा साराभिज्ञा जगति कृतिनः जगति कृतिनः संश्रयन्ते दये त्वा संश्रयन्ते दये त्वा इति इति दयाशतके दयाशतके पञ्चश्लोकाः पञ्चश्लोकाः अथनवग्रह प्रार्थना अथनवग्रह प्रार्थना आरोग्यं पद्मबन्धुः आरोग्यं पद्मबन्धुः नितरतु नितराम् नितरतु नितराम् सम्पदं सीतरश्मिः सम्पदं सीतरश्मिः भूलाभं भूमिपुत्रः भूलाभं भूमिपुत्रः सकलगुणयुताम् सकलगुणयुताम् वाग्विभूतिञ्च सौम्यः वाग्विभूतिञ्च सौम्यः सौभाग्यं देवमन्त्री सौभाग्यं देवमन्त्री रिपुभयशमनम् रिपुभयशमनम् भार्गवशौर्यमार्किः भार्गवशौर्यमार्किः दीर्घायुः सैंहिकेयः दीर्घायुः सैंहिकेयः विपुलतरयशः विपुलतरयशः केतुराचन्द्रतारम् केतुराचन्द्रतारम्
अरिष्टानि प्रणश्यन्तु अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च दुरितानि भयानि च शान्तिरस्तु शुभमेस्तु शान्तिरस्तु शुभमेस्तु ग्रहाः कुर्वन्तु मङ्गलम् ग्रहाः कुर्वन्तु मङ्गलम् अथ क्षमा प्रार्थना अथ क्षमा प्रार्थना यदक्षरपदभ्रष्टम् यदक्षरपदभ्रष्टम् मात्राहीनम् च यद् भवेत् तत्सर्वं क्षम्यतां देव तत्सर्वं क्षम्यतां देव नारायण नमोस्तुते नारायण नमोस्तुते अथ भगवत्समर्पणम् अथ भगवत्समर्पणम् कायेन वाचा मनसेन्द्रियैर्वा कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि नारायणायेति समर्पयामि अथ मङ्गलम् श्रियःकान्ताय श्रियःकान्ताय कल्याणनिधये कल्याणनिधये निधयेऽर्थिना निधयेऽर्थिना श्रीवेङ्कटनिवासाय श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् श्रीनिवासाय मङ्गलम् नमो आञ्जनेयं नमो दिव्यकायं नमो वायुपुत्रं नमो सूर्यमित्रं नमो निखिलरक्षाकरं रुद्ररूपं नमो मारुतिं रामदूतं नमामि नमो वानरेशं नमो दिव्यभासं नमो वज्रदेहं नमो ब्रह्मतेजम्